उद्देशः लक्षणं परीक्षा इति शास्त्रस्य प्रवर्तिक्रमः तत्र लक्षितस्य विभागवचनं अपि भवति यतो हि उद्दिष्टस्य विभक्तस्यापि लक्षणम् उच्यते यथा पदार्थाः सप्त इति उद्दिष्टाः तत्र विभागः सप्त द्रव्यस्य नव इति सप्तपदार्थानामपि लक्षणं वदति व्यवच्छेदकधर्मम् उपपादयति एवञ्च अवान्तररूपेण नवद्रव्याणां चतुर्विंशति गुणानाञ्च व्यवच्छेदकधर्मरूपं लक्षणम् उपपादयति विभक्तस्यापि लक्षणमुच्यते इत्यर्थः तदेव तत्र यथा इत्येवं रूपेण एकः दृष्टान्तः अपि उपादाय उपपादितः लक्षणं सम्भवति न वा इति तु परीक्षा अस्त्येव इदानीम् अत्रापि षोडशपदार्थाः प्रोक्ताः प्रमाणं प्रमेयं संशयः इत्यादिना अत्र प्रथमं तु प्रमाणम् इति तस्य एकः अवान्तरविभागः भवति प्रमाणानि चत्वारि तदनन्तरं च विभक्तस्यापि तस्य असाधारणधर्मकथनं लक्षणं भवति प्रमाणस्यापि लक्षणं विभक्तस्यापि प्रमाणस्य नाम प्रत्यक्षादीनाम् अपि असाधारणधर्मः उच्यते इत्यर्थः तर्हि इदानीमत्र सर्वप्रथमं विभागवचनम् इति वक्तव्यं खलु अतः तद्दर्शयति अत्र अथ उद्दिष्टस्य विभागवचनं उद्दिष्टस्य प्रमाणप्रमेयम् इत्यादिना उद्दिष्टस्य तस्य प्रथमस्य प्रत्यक्षस्य प्रमाणस्य विभागवचनम् प्रत्यक्षानुमानोपमानशब्दाः प्रमाणानि इति विभागवचनमेव सूत्रकारः सूत्रयति प्रत्यक्षानुमानोपमानशब्दाः प्रमाणानि इति तत्र प्रत्यक्षम् अनुमानम् उपमानं शब्दः प्रत्यक्षञ्च अनुमानञ्च उपमानञ्च शब्दश्च प्रत्यक्षानुमानोपमानशब्दाः तानि प्रमाणानि तर्हि किं तत्र प्रत्यक्षं तद्भक्ति अक्षस्य प्रतिविषयं वृत्तिः प्रत्यक्षम् अक्षं नाम इन्द्रियम् अक्षस्य इति द्विवारं तत्र उक्तं प्रत्येकम् इन्द्रियम् इत्यर्थः चक्षुरिन्द्रियं श्रोत्रेन्द्रियं मम इन्द्रियम् एवञ्च भवता इन्द्रियं तत्प्रति विषयं प्रतिविषयं प्रत्येकस्मिन्नपि प्रत्येकमपि विषयम् उद्दिश्य विषयं यद्वर्तते तेन सह वृत्तिः भवति वृत्तिः नाम सम्बन्धः वृत्तिः नाम सम्बन्धः सः सम्बन्धः कीदृशः भवति किरणस्य साक्षात् तेन सह सम्बन्धो भवति तदेव सन्निकर्षः इत्युच्यते कुत्रचित् सन्निकर्षः न भवति तत्र ज्ञानं सन्निकर्षरूपेण भवति तदेव मुक्तावल्यादिषु उपवादितमासीत् प्रत्यासक्तिः ज्ञानलक्षणा प्रत्यासक्तिः योगलक्षणा प्रत्यासक्तिः इत्यादिरूपेण इदानीम् अहं पुस्तकम् इति उक्त्वा पुस्तकं दर्शयामि अथवा पुस्तकम् इदं पुस्तकम् इति दर्शयामि तदानीं पुस्तकज्ञानं भवति
पुस्तकत्वेन रूपेण सर्वेषां पुस्तकानां ज्ञानमपि भवति सर्वदा प्रत्येकमपि पुस्तकम् उपादाय इदं पुस्तकम् इदं पुस्तकम् इति उक्त्वा दर्शनीयं न भवति एकवारं पुस्तकमिति दर्शयित्वा तद्विषयकज्ञानं प्रदत्तं चेत् अलम् अनन्तरं यत्र क्वापि पुस्तकमायाति तं एषः पुस्तकम् इत्येव गृह्णाति दर्शनम् एवञ्च साक्षात्कारः तद्विषये आसीत् एतद्विषये तु नासीत् अतः पुनः दर्शनीयमिति न भवति तर्हि ज्ञानं कथमभूत् एतस्य पूर्वं दृष्टमेव न खलु इति चेत् भूतस्य भविष्यतः वर्तमानानाञ्च सर्वेषां पुस्तकजातीयानां ज्ञानं भवति तदपि ज्ञानं प्रत्यक्षात्मकमेव परन्तु तत्र वस्तु एव नास्ति खलु सन्निकर्षः न भवति खलु इति चेत् तत्र ज्ञानमेव सन्निकर्षः इति ज्ञानलक्षणप्रत्यासत्या भूत भवद् भविष्यतां सर्वेषामपि पुस्तकानां ग्रहणं भवति इत्येवं रूपेण उपपादयन्ति खलु अतः सन्निकर्षः षड्विधः भवति अथवा ज्ञानं सन्निकर्षरूपेण भवति तदेव अत्र वृत्तिः कुत्रचित् सन्निकर्षः वृत्तिः कुत्रचित् ज्ञानं वृत्तिः तदेव प्रत्यक्षम् अतः तद् दर्शयन्ति वृत्तिस्तु सन्निकर्षो ज्ञानं वा वृत्तिः कथं भवति इति चेत् वृत्तिः कथं वृत्तिः इत्याकारकः कः इति चेत् वृत्तिरित्याकारकः सन्निकर्षः नाम सम्बन्धः इत्यर्थः वर्तते इति वृत्तिः चक्षुरिन्द्रियं विषये वर्तते विषयं प्राप्नोति विषयं चक्षुरिन्द्रियं स्वकिरणैः प्राप्नोति इन्द्रियस्य वस्तुना सह यः सम्बन्धो भवति तं सम्बन्धमेव सन्निकर्षशब्देन व्यवहरन्ति सः सन्निकर्षः षड्विधः सः सन्निकर्षाख्या वृत्तिः षड्विधा इत्यर्थः कुत्रचित् ज्ञानमेव सन्निकर्षो भवति अतः ज्ञानं वा इत्युक्तं सन्निकर्षः ज्ञानं वा तत्र वृत्तिः यदा वृत्तिः नाम यदा सन्निकर्षः तदानीं ज्ञानं भवति यदा सन्निकर्षः इति चेत् इन्द्रियस्य विषयेण सह यदा सम्बन्धः तदानीं ज्ञानं तदानीं परमात्मकं ज्ञानं यदा विषयेण सह इन्द्रियस्य सन्निकर्षो न भवति यावत् यावान् सन्निकर्षो भवति तावदेव ग्रहणं भवति पूर्णरूपेण सन्निकर्षो भवति चेत् पूर्णं गृह्णाति कदाचित् किञ्चिदेव गृह्णाति कदाचित् अन्यं कमपि धर्मं गृह्णाति तदानीं भ्रमः भवति विद्यमानमेव धर्मं यदि गृह्णाति चक्षुरिन्द्रियं ग्रहणं करोति तदानीं तज्ज्ञानं प्रमितिः इत्युच्यते नाम प्रमात्मकं ज्ञानम् इत्यर्थः अतः दर्शयति यत् यदा सन्निकर्षः तदा ज्ञानं प्रमितिः यदा च जानाति तदनन्तरमेव स्वीकर्तव्यम् उत त्यक्तव्यम् इति बुद्धिरुदेति ज्ञानानन्तरमेव खलु प्रथमं ज्ञानं ज्ञानं भवति चेत् तज्ज्ञानं तज्ज्ञाने यो विषयः सः अपेक्षितः चेत् उपादत्ते सः नापेक्षितः चेत् त्यजति मध्ये मार्गे आगच्छति पाषाणादिकमपि पश्यति सस्यादिकमपि पश्यति तृणादिकमपि पश्यति तत् नापेक्षितम् अतः न उपादत्ते अपेक्षितं चेत् स्वीकरोति हा अद्य पूजायां मत्कृते एषः तृणविशेषः अपेक्षितः तदानीं स्वीकृत्य गच्छति
नाम उपादत्ते ज्ञान अनन्तरमेव उपादानम्। अतः ज्ञानं कथं प्रवर्तते इत्यस्य कृते उपपादनमपि कुर्वन्ति। जानाति इच्छति यतते, सत्यं खलु, तदनन्तरमेव करोति। जानाति ज्ञानानन्तरं तद्विषये इच्छा भवति चेत् यत्नं करोति, यत्नं करोति अनन्तरमेव तद्गृह्णाति उपादत्ते। जानाति नेच्छति तदानीं त्यजति, न स्वीकरोति, यत्नमेव न करोति। नयतते न स्वीकरोति, नयतते त्यजति। छात्राः गुरुकुलम् आगच्छन्ति, एतादृशं ज्ञानम् अपेक्षितम् इति जानन्ति, ये जानन्ति ते इच्छन्ति, इच्छानुसारं प्रयत्नं कुर्वन्ति, अतः ज्ञानं प्राप्नुवन्ति, उत्तरोत्तरं प्रगतिपथं गच्छन्ति। ये आगच्छन्ति ज्ञानमेव न भवति, तदानीमपि इच्छा न उदेति, केचन ज्ञानं भवति तदा तथापि नेच्छन्ति, तदानीं तेषां कृते यत्नः न भवति, यत्नो न भवति, अतः अग्रेसराः न भवन्ति। लोकेऽपि एवमेव अस्ति। अतः जानाति इच्छति यतते इत्याधारेण आलोकयामः चेत् यदा ज्ञानं तदानीमेव हानोपादानम् उपेक्षा बुद्धयः, हानम् उपादानम् अथवा उपेक्षा उभयथापि अस्ति। तत् तृणादिकम् अपेक्षितं तर्हि प्रयत्नपूर्वकं स्वीकरोति उपादत्ते, यदि तृणादिकं नापेक्षितं तर्हि उत्पाट्य त्यजति। अपेक्षितमपि न नापेक्षितमपि न तदानीम् उदासीनः गच्छति, उपेक्षां करोति। वो है तो भी मुझे कोई प्रॉब्लम नहीं है, वो नहीं है तो भी कुछ प्रॉब्लम नहीं है, तदानीम् उपेक्षा। ये है तो मुझे तकलीफ है, तदानीं तत्रण विशेषम तस्मात् उत्पाट्य परित्यजति, बहिर्निस्सारे। इच्छति तर्हि यत्नपूर्वकम् उपादत्ते, स्वीकरोति। अतः वदन्ति हानोपादान उपेक्षा बुद्धयः एव ज्ञानस्य फलम्। जानाति चेत् किं भवति चेत् एतत् त्रयमेव भवेत्। ज्ञानस्य किं फलं? हानम् उपेक्षा अथवा उपादान। अतः ज्ञानम् अपेक्षितं, ज्ञानस्य कृते प्रमाणानि अपेक्षितानि, प्रमाणानि सन्निकर्षद्वारा एव विषयं गृह्णन्ति, ग्राहयन्ति। जानाति कः? आत्मा। तत्कृते एतत्तु उपकरणम् इन्द्रियम्, इन्द्रियरूपम् उपकरणं विषयं प्राप्नोति। कथं प्राप्नोति चेत् वृत्त्या, सन्निकर्षः अथवा ज्ञानं, सा एव अत्र वृत्तिः। प्राप्नोति, प्राप्य जानाति ज्ञानानन्तरम् उपादे हानिः, उपादानम् उपेक्षा वा जायते, उपेक्षा बुद्धिर्वा भवति इत्यर्थः। तदेव अत्र ज्ञानस्य प्रमितेः फलम्। अनुमानम् यथा प्रत्यक्षम्
तथा अनुमानमपि प्रमाणं। अनुमाने वृत्तिः न भवति, सन्निकर्षः न भवति, अतः अनुमानमपि एकं प्रमाणं खलु। ज्ञानं भवति, कथं भवति तद्वदति। मितेन लिङ्गेन अर्थस्य पश्चान्मानम् अनुमानम्। मितेन अर्थस्य अनुमानम् इति शब्दः एव स्पष्टं वदति। अनु अनुसृत्य मानम्, कमनुसृत्य प्रत्यक्षम् अनुसृत्य, मानं नाम प्रमाणं, प्रत्यक्षम् अनुसृत्य यत् प्रमाणं भवति तदेव अनुमानम्। अदृश्यमानस्य वह्नेः ज्ञानं भवति, तत् अनुमानं। कथं भवति? प्रत्यक्षेण दृश्यमानं धूमम् अनुसृत्य तद्विषयकं ज्ञानं प्राप्नोति, वह्ने विषयकं ज्ञानं प्राप्नोति। अतः वह्निः प्रत्यक्षेण दृश्यमानं परिदृश्यमानं धूमम् अनुसृत्य गृह्णाति। अनुसृत्य ग्रहणं यस्मात् भवति तत् अनुमानम्। अनुसृत्य ग्रहणं कस्मात् भवति? व्याप्तिज्ञानात् भवति। यत्र यत्र धूमः तत् तत्र वह्निः यथा महानसम् इत्याकारक व्याप्तिज्ञानादेव तत् प्रमाणं भवति, अनुसृत्यमानं भवति, वह्निविषयकं ज्ञानं जायते। अतः अनुमानम् इत्युच्यते। प्रत्यक्षमनुसृत्य व्याप्तिज्ञानं प्रमाणं भवति, अतः व्याप्तिज्ञानम् अनुमानम् इत्यर्थः। केन भवति तत्? अतः दर्शयति मितेन लिङ्गेन, मितेन ज्ञातेन इत्यर्थः। मितं ज्ञातम्, अनुमितम् अनुसृत्य मितं ज्ञातम्, अनुसृत्य ज्ञातम् इत्यर्थः। व्याप्तिज्ञानम् अनुसृत्य ज्ञातम् इत्यर्थः। प्रत्यक्षम् अनुसृत्य ज्ञातम् इत्यर्थः। मितेन ज्ञाने लिङ्गेन, मितेन लिङ्गेन कारणेन, मितेन ज्ञातेन लिङ्गेन। लिङ्गं तु ज्ञातं, कथं ज्ञातं? प्रत्यक्षेणैव दृश्यमानं वर्तते, तत्तु लिङ्गं धूमः। मितेन लिङ्गेन ज्ञातेन धूमेन अर्थस्य वह्नेः पश्चात् अनन्तरं मानम् अनुमानम्, पश्चान्मानम् अनुमानम्, उपमानं सारूप्यज्ञानं यथा गौरैव गौरैव गवयम् इति सारूप्यं तु सामान्ययो। उपमानं विद्यते किम्? उपसमीपे मानम्, तस्य समीपे इत्यर्थः। गोः समीपे गवयः, तत्सादृश्यम् इत्यर्थः। अतः सादृश्यं विद्यते किं? सारूप्यज्ञानं, समानरूपता। ज्ञानेनापि समानरूपता भवेत्, अन्येन केनापि येनापि धर्मेण समानता वर्तते चेत् तत्र उपमानम् तत् उपमानं भवति। यथा गौरयं गौरेव गवयम् इति गवय इति गौरेव गवय इति यथा गौरेवं गवय इति यथा गौः एवं गवयः गौरेव हा एव चेत् तत्र गौ चेसि गौ सादृश्यम् इत्यर्थः। यथा गौः एवं गवयः तत्सादृश्यम् इति चेत् कोऽर्थः? सारूप्यज्ञानं, समानरूपता। समानरूपता इत्यस्य सारूप्यञ्च सामान्ययोगः। शब्दः प्रत्यक्षम् अनुमानम् उपमानं शब्दः। शब्द्यते इति शब्दः, शब्द्यते अनेन अर्थः, अर्थः अनेन शब्द्यते। अनेन प्रमाणेन शब्द्यते इत्यर्थः।
इत्यभिधीयते ज्ञाप्यते। उपलब्धि साधनानि प्रमाणानि इति समाख्या निर्वचन सामर्थ्यात् बोद्धव्यम् प्रमीयते अनेन इति करणार्थाभिधानो हि प्रमाणशब्दः तद्विशेष समाख्यापि तथैव व्याख्यातम्। उपलब्धि साधनानि प्रमाणानि, उपलब्धि नाम ज्ञानम्, ज्ञानस्य साधनानि प्रमाणानि, प्रत्यक्षम् अनुमानम् उपमानम् शब्दः इति। तत् साधनानि समाख्या निर्वचन सामर्थ्यात् बोद्धव्यम्। प्रमाणस्य समाख्या नाम वाचकः शब्दः, तस्य निर्वचनं पश्यामः चेत् तस्य अर्थः कः इति ज्ञायते, तस्य बोधः भवति। अतः निर्वचनसामर्थ्यादेव तानि बोद्धव्यानि, कानि प्रमाणानि, कानि तानि प्रमाणानि, उपलब्धिसाधनानि नाम ज्ञानसाधनानि। अस्मत्कृते या उपलब्धिः भवति ज्ञानस्य, तदवगमने इमानि साधनानि इत्यतः। पश्यन्तु, समाख्यानिर्वचनसामर्थ्याद् बोद्धव्यम्। तर्हि अत्र समाख्यानिर्वचनं किं? प्रमाणम् इत्यस्ति, प्रमाणम् इत्याकारकं तद्वाचकः शब्दः, तत्र समाख्यानिर्वचनं कथम् इत्युक्ते वदति प्रमीयते अनेन अर्था इति प्रमाणम्। प्रमीयते अनेन करणव्युत्पत्तिः, समाख्यायाः प्रमाणशब्दस्य प्रमाण वाचकस्य इत्यर्थः। व्युत्पत्तिः का इति चेत् करणव्युत्पत्तिः। प्रमीयते अनेन इत्यर्थः प्रमासाधनम् इत्यर्थः। प्रमाण नाम यथार्थज्ञानं, यथार्थज्ञानस्य कृते इमानि चत्वारि साधनानि इत्यर्थः। यथार्थज्ञानप्रमाणभूतानि तात्पर्यम्। इति समाख्या निर्वचन सामर्थ्यात् बोद्धव्यम्। प्रमीयते अनेन इति करणार्थाभिधानो हि प्रमाणशब्दः तद्विशेषसमाख्यायापि तथैव व्याख्यानम्। तद्विशेषसमाख्या इति चेत् का? तद्विशेषसमाख्या इति चेत् ऐन्द्रियिकप्रत्यक्षम् इत्यादि भवति, लौकिकप्रत्यक्षम् अलौकिकप्रत्यक्षम्। लौकिकेन येन केनापि प्रमीयते चेत् तत् लौकिकप्रत्यक्षं भवति। अतः अवान्तरस्यापि समाख्या आधारेणैव अर्थावबोधः प्राप्तव्यः। अत्र प्रमाणस्य विशेषसमाख्या का इति चेत् लौकिकप्रत्यक्षम् अलौकिकप्रत्यक्षम्। प्रमाणस्य विशेषसमाख्या का इति चेत् प्रत्यक्षस्य विशेषसमाख्या लौकिकप्रत्यक्षम् अलौकिकप्रत्यक्षम्। प्रमाणस्य विशेषसमाख्या इति चेत् प्रत्यक्षम् अनुमानम् उपमानं शब्दः। अतः प्रमीयते अनेन इति प्रमाणम्। प्रमीयते अनेन इन्द्रियैः इति प्रत्यक्षम्। प्रमीयते अनेन व्याप्तिज्ञानेन इति चेत् अनुमानम्।
प्रमीयते अनेन सादृश्यज्ञानेन इति चेत् उपमानम् प्रमीयते अनेन शब्देन इति शब्दः अस्तु शब्दः प्रमीयते अनेन इति चेत् शब्देन इति शब्दः तत् शब्दात् सम्प्रमाणम् किं पुनः प्रमाणानि प्रमेयमभिसन्धत्ते अथ प्रमेयं व्यवतिष्ठन्ते उभयथा दर्शनम् अस्त्यात्मा इत्युपदेशात् प्रतीयते प्रमाणमित्युक्तम् यदि अवांतर सः भेदः विभागवचनं तर्हि एकस्य असाधारणधर्मः अन्यस्मिन् न भवेत् प्रमाणं प्रमेयात् सर्वथा भिन्नम् इत्यतः किमिदानीं प्रमाणं प्रमेयं न भवति अतः प्रमेयलक्षणं प्रमाणमपि एकं प्रमेयमेव अतः प्रमीयते अनेन इति प्रमाणं प्रमीयते इति कर्मणि व्युत्पत्तिः क्रियते चेत् प्रमेयं भवति प्रमीयते इति प्रमेयम् इति चेत् तत्तादृशं प्रमीयते इत्याकारकं कर्मणि व्युत्पत्ति अर्थः इत्याकारकः कर्मणि व्युत्पत्ति अर्थः प्रमाणमपि भवति प्रमाणमपि प्रमीयमाणमेव खलु प्रत्यक्षेण भवति चेत् प्रत्यक्षेण अनुमानं भवति चेत् अनुमानेन परन्तु प्रमेयं तु एकं प्रमाणमपि एकं प्रमेयमेव खलु प्रमाणमपि प्रमेयमेव इति भवति चेत् तर्हि प्रमेयम् अभिसप्लवन्ते तत्र सङ्ग्रहः भवति इत्यर्थः अथ प्रमेयं व्यवतिष्ठन्ते अथवा प्रमाणं प्रमेयात् सर्वदा भिन्नं भवति किमत्र अन्यथा उद्देशः लक्षणं परीक्षा इति त्रिविधाशास्त्रस्य प्रवृत्तिः इत्यादिना पीठिकाम् आरचय्य तदाधारेणैव विभागः इति चेत् तदानीं प्रमाणधर्मः प्रमेयेन भवेत् प्रमेयधर्मः प्रमाणेन भवेत् प्रमेयं तु एतत् सर्वमस्ति अतः एतत् प्रमाणं न अभिसम्प्लवन्ते इति कथम् अभिसम्प्लवन्ते एव किं पुनः प्रमाणानि प्रमेयमभिसम्प्लवन्ते अथ प्रमेयं व्यवतिष्ठन्ते उभयथा तदर्शनम् इत्याप्तोपदेशात् प्रतीतेः है न आप्तोपदेशात् प्रतीयते तत् अनुमानं तदग्रे आलोकयामः समझ में आ रहा है जी